योगदर्शनस्य प्रथमः वक्ता पतञ्जलिमहर्षिः न भवति। सम्प्रदायात् प्राप्तां विद्याम् अयं मुनिः केवलं प्रवर्तितवान्। प्रवर्तितवान् नाम अग्रे सारितवान् इत्यर्थः। परम्परातः प्राप्तं ज्ञानं तत्तत् कालोपयोगयोग्यतया ग्रन्थात्मना सह सङ्क्रामितवान्। तस्मात् सः आदिमप्रवर्तकः नास्ति। सर्वमेव ज्ञानं लोके अपौरुषेयम् एव भवति। पौरुषेयं ज्ञानमिति जगति किमपि न भवति। पुरुषात् निर्मितं ज्ञानम् इत्यदि लोके अस्ति वा? पुरुषात् निर्मितं ज्ञानं किमपि नास्ति। तत् व्यावहारिकं ज्ञानं भवतु पारमार्थिकं वा भवतु, तत् पुरुषेण निर्मितं न भवति, पुरुषेण दृष्टं भवति। एवं योगज्ञानं योगशास्त्रमपि तादृशमेव भवति। हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः इति योगी याज्ञवल्क्यस्य वाक्यमस्ति। हिरण्यगर्भः योगस्य प्रथमः वक्ता भवति इति। हिरण्यगर्भः सृष्टिकर्ता ब्रह्म। कथमेवम् उक्तम् इति चेत् प्रलयकालादनन्तरं सृष्टेः आरम्भे सृष्टिं कर्तुम् इच्छन् भगवान् ब्रह्मा हिरण्यगर्भः किं करोति? पूर्वसृष्टौ स्थितं सर्वमेव ज्ञानं पुनः लोके प्रवर्तयति। सः स्मरति सर्वम्। अतः धाता यथा पूर्वम् अकल्पयत् इत्युच्यते खलु। हिरण्यगर्भः एव पूर्वं जायते। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् इति। तस्मात् सर्वस्य शास्त्रस्य आदिमः वक्ता स एव भवति। अतः हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः इति यदुक्तं तत् एवं दृष्ट्या उक्तमस्ति। ततः परवर्तिनि काले तच्छिष्याः तत्तत् शास्त्रं श्रुत्वा श्रुत्वा गुरु शिष्य परम्परायां शास्त्रमेतत् प्रवर्तितवन्तः। अस्माकं काले पातञ्जलयोगनाम्ना अस्य शास्त्रस्य प्रसिद्धिः अथवा परिचयः प्राप्यते। पतञ्जलिमहर्षिरेव अस्य आदिपुरुषः नास्ति। पतञ्जलिमहर्षेः ग्रन्थः अष्टाङ्गयोगशास्त्रम् इति अस्माभिः दृश्यते। अत्र अष्टौ अङ्गानि सन्ति। द्वितीयपादे किञ्चित् सूत्रमस्ति। यम नियम आसन प्राणायाम प्रत्याहार धारण ध्यान समाधयः अष्टौ अङ्गानि इति। अर्थात् अयं योगः इति यः अस्ति अस्य योगस्य अष्टौ अङ्गानि सन्ति। द्वितीयपादसूत्रे तदस्ति। अत्र अस्माभिः पूर्वं द्रष्टव्यमस्ति योगस्य योगः इति शब्दस्य अर्थः कः, तात्पर्यं किम् इति। योगः इति तु अनेकधा प्रयुज्यते योगशब्दः। प्रकृतशास्त्रे अस्य योगशब्दस्य कः अर्थः इति। योगशास्त्रं पूर्वमधीतमस्ति वा कैश्चिदत्र? न पठितमस्ति। अपठितं चेत् अपराधः नास्ति। योगः विद्यानाम् अत्युन्नतं साधनं योगः। योगः आत्मप्राप्तेरुपायः। भारतीयसंस्कृतौ शिखरस्थानीयः भवति मोक्षपुरुषार्थः।
मोक्षस्य प्राप्त्यर्थम अन्येषाम् अन्येषां जीवनसाधनानां व्यवस्थापनं शास्त्रकारैः कृतमस्ति। जीवनसाधनम् अन्यत् यद्यदस्ति अस्माकम् अथवा जीवनप्रक्रिया या या अस्ति सा पूर्णतया धर्माधीना भूत्वा मोक्षं प्रति साधनं भवति भारतीयजीवनपद्धतौ। मोक्षः परम गन्तव्यं स्थानम् इति उच्यते। मोक्षः स्वस्वरूपलाभः, अनन्त आनन्दलाभः। योगशास्त्रेऽपि मोक्षः चितिशक्तेः स्वरूपप्रतिष्ठा इति अन्तिमसूत्रे कथयति। चितिशक्तिर्नाम चैतन्यम् आत्मा। आत्मनः स्वस्वरूपप्रतिष्ठा एव मोक्षः इति अस्मिन् योगशास्त्रेऽपि सूत्रकारस्य निर्णयः अस्ति। सः परमपुरुषार्थः। तत्प्राप्तेः मार्गे उपायाः अनेके सन्ति। तत्र अन्तिमस्तरे तिष्ठति अयं योगः। तस्मात् याज्ञवल्क्यस्मृतौ एकं वदति, इज्याचार दमाहिंसा दान स्वाध्याय कर्मणाम् अयं हि परमो धर्मः यद्योगेन आत्मदर्शनम्। इज्या नाम यज्ञादिकार्यं, पूजाकार्यम्। इज्या आचारः, सदाचारः। दमः अहिंसा, दानं, स्वाध्यायः इत्यादीनां श्रुतिशास्त्रोक्तानां कर्मणां परमः धर्मः, परमं फलं किम् इति चेत्, परमसिद्धिः अन्तिमफलं किम् इति चेत् अयं हि परमो धर्मः यत् योगेन आत्मदर्शनम्। योगेन योगोपायेन आत्मसाक्षात्कारः। दर्शनं नाम अत्र साक्षात्कारः इत्येव अर्थः। साक्षात्कारः नाम अनुभवपूर्वकज्ञानं खलु। यज्ञादिकर्मणामपि परमं फलम् एतत्। तस्मात् कृष्णेनापि उक्तं जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते इति। एवं योगस्य महत्त्वमस्ति। भागवते अन्ते श्रीकृष्णस्य अन्तिम आध्यात्मिकप्रवचनम् उद्धवगीता इति नाम्ना प्रसिद्धमस्ति। श्रीकृष्णस्य देहत्यागात् पूर्वं कृष्णः तत्त्वोपदेशं कृत्वा देहत्यागं करोति। तत्र किञ्चित् वचनमस्ति, दानं स्वधर्मः नियमो यमश्च तपश्च कर्माणि च सद्व्रतानि सर्वे मनोनिग्रहलक्षणान्ताः परो हि योगः मनसः समाधिः। प्रथमतः आरभ्य दानं स्वधर्मः नियमः यमः तपः कर्माणि व्रतानि सर्वाणि यानि सन्ति तेषाम् अन्तिमं फलं किम् इति चेत् मनसः समाधिः। तेषाम् अन्तिमं फलं मनसः समाधिः। समाधिशब्दस्य अग्रे अर्थं वयं द्रक्ष्यामः, किन्तु प्रसङ्गतः किञ्चित् अहमिदानीं स्पृशामि। समाधिशब्दस्य अर्थः एकनिष्ठता अथवा एकाग्रता इत्यर्थः। परो हि योगो मनसः समाधिः। तस्मात् अयं योगः यः अस्ति, योगः आत्मप्राप्त्युपायः अपि च अयम् अत्युन्नतस्तरीयः। एषा योगविद्या सूत्रात्मना प्राप्ता अस्ति अस्माकम्। अत्र योगशब्दस्य अर्थः पूर्वमस्माभिः इदानीं द्रष्टव्यः अस्ति। अत्र धातुत्रयं दृश्यते युजिर् योगे, युज संयमने, युज समाधौ इति धातुत्रयम् अत्र दृश्यते। युजिर् योगे,
युज समाधौ अपि च युज संयमने। युज संयमने इति धातुः चुरादिगणीयः भवति, किञ्चित् अप्रसिद्धः किन्तु धातुपाठे लभ्यते। एवं योगः इति शब्दः अस्मादपि प्राप्तुं शक्यः, अस्मादपि प्राप्तुं शक्यः, अस्मादपि प्राप्तुं शक्यः अस्ति, त्रिभ्यः अपि प्राप्तुं शक्यः अस्ति। किन्तु प्रकृतयोगशास्त्रे योगशब्दः कस्मात् चिन्तनीयः इत्येतत् अत्र ज्ञातव्यमस्ति। तस्मात् योगशब्दार्थः पूर्वं ज्ञातव्यः। योगस्य अर्थं सूत्रकारः स्वयम् अवदत्। किमवदत् इति चेत् योगः चित्तवृत्तिनिरोधः। तत्तु बहु प्रसिद्धमेव सूत्रम्। चित्तवृत्तीनां निरोधः योगः। चित्तवृत्तिर्नाम चित्तस्य आलोचनात्मक तरंगाः, विचाराः। वृत्तिः इति शब्देन उच्यते। चित्तवृत्तीनां निरोधः। निरोधः इति यः शब्दः अस्ति, इमं शब्दं केचित् जनाः अन्यथा गृहीतवन्तः। निरोध शब्दस्य साधारणतया लोकपरिचितः अर्थः अस्ति निग्रहः इति। निरोधः, निग्रहः। किन्तु योगशास्त्रे अयमर्थः न युज्यते। प्रकृतयोगशास्त्रे अयमर्थः न युज्यते। प्रकृते योगशास्त्रे अत्र व्यासभाष्यमप्यस्ति योगः समाधिः इति। योगः इति शब्दस्य अर्थः समाधिः। समाधिः नाम चित्तस्य एकाग्रता। एकाग्रता समाधिः। तस्मात् निरोधः नाम निग्रहः नास्ति। निग्रहस्य फलं यदस्ति एकाग्रता, तस्य योगः इति नाम। तस्मात् युजिर्योगे, योगः नाम संबंधः इत्यर्थः। संसर्गः, संबंधः। योगः संसर्गः, संबंधः। संबंधार्थकात् युजिर् धातोः योगशब्दः अत्र न वक्तव्यः। प्रसंगान्तरे तु संभवितुमर्हति, अत्र न भवति। किन्तु कासुचित् योगप्रक्रियासु जीवात्म परमात्मनोः मेलनं योगः इत्यपि व्यवहारः अस्ति। एवं देहे मूलाधारस्थाने जीवः तिष्ठति। अस्य जीवस्य सुषुम्ना मार्गेण सहस्रारचक्रे स्थितेन परमेश्वरेण साकम् अस्य जीवात्मनः मेलनं योगः इत्यपि योगप्रक्रिया अस्ति। तादृशदृष्ट्या युजिर्योगे योगः, संयोगः, सम्बन्धः इति फलति। किन्तु प्रकृतयोगे तु युज समाधौ इति धातुः वक्तव्यः। संयमनार्थकात् अपि न भवति। किमर्थं? संयमनस्य फलं समाधिः। समाधिः एकाग्रता। तस्मात् युज समाधौ इत्यस्मात् घञ् प्रत्यये कृते योगः इति शब्दः निष्पन्नः इति वक्तव्यं भवति। भगवद्गीतायाः भाष्ये शङ्कराचार्यैरपि उक्तमस्ति योगः चित्तसमाधानम् इति। समाधानं समाधिः, योगः चित्तसमाधानम्। स एव वस्तुतः योगः। चित्तसमाधानार्थम् अन्यान्यमार्गास्तु सन्ति एव। अपि च अत्र क्रियायोगः इति मुख्यतया उच्यते। क्रियायोगः। क्रियायोगः अस्माकं वङ्गदेशे एव सुप्रसिद्धः आसीत्। वङ्गदेशीयः मूलतः, किन्तु काश्यां बहु प्रसिद्धः जातः।
तस्य नाम लेहडी वा एवं किमपि अस्ति खलु माणिक् न वक्ष्यामि अहं नेक्स्ट् वक्ष्यामि। सः क्रियायोगस्य सम्यक् निरूपकः आसीत्, अपि च सः ब्रह्मज्ञानी अपि आसीत्। क्रियायोगमाध्यमेन एव ब्रह्मज्ञानमपि प्राप्तवान् आसीत्। क्रियायोगः इत्यपि अस्य नाम। सांख्यशास्त्रं यदस्ति, सांख्यशास्त्रं नाम तत्त्वस्य निश्चयः। संख्या नाम बुद्धिः, संख्या नाम बुद्धिः अथवा विचारः, चिन्तनम् इत्यर्थः। संख्या, चर्चा, विचारणा अमरकोशे। संख्यातः चिन्तनबलात्, विवेकबलात् आगतं ज्ञानं सांख्यं भवति। सांख्यं तत्त्वस्य निश्चयः। निश्चयमात्रेण सर्वं न भवति, तत् अस्माभिः अनुष्ठातव्यं भवति, अनुष्ठानेन प्राप्तव्यं भवति। स च अनुष्ठानमार्गः क्रियायोगः। अर्थात् सांख्यस्य यत् तत्त्वमस्ति तदेव प्रायः अत्रापि अङ्गीक्रियते, किन्तु अत्र क्रिया उच्यते, योगसाधनक्रियाः उच्यन्ते। तस्मात् अस्य क्रियायोगः इत्यपि नाम अत्र अस्ति। योगक्रिया अपि मुख्यतया अष्टाङ्गात्मना भवति। तदेव मया पूर्वमुक्तमासीत् यमादिशब्देन। यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणं, ध्यानं, समाधिः इति 8 अङ्गानि। एवमस्य योगस्य साधारणस्वरूपम्। अत्र योगः इति यः शब्दः आगच्छति सः अन्यत्र अन्यत्रापि समन्वयं प्राप्नोति। योगप्रत्युक्ताधिकरणम् इति ब्रह्मसूत्रे कश्चन भागः अस्ति। अर्थात् योगशास्त्रस्य सिद्धान्तस्य खण्डनं क्रियते। सूत्रकारैरपि तत् योगप्रत्युक्ताधिकरणम् इत्येव भवति। योगप्रत्युक्ताधिकरणे भाष्यकारैः उच्यते योगस्य यस्मिन् अंशे अस्माकं श्रुतेः विरोधो जायते सः अंशः अस्माभिः त्यज्यते। योगशास्त्रस्य येन अंशेन अस्माकं श्रुतौ विप्रतिपत्तिर्न भवति, विरोधो न भवति, सः अंशः अस्माभिः गृह्यते। यतोहि योगशास्त्रं साम्प्रदायिकैः आदृतमस्ति इति। सत्यमेव अस्ति, तत् योगशास्त्रं सम्प्रदायतः आदृतमस्ति प्राचीनकालादपि। नवीनन्यायादिवत् तत् साम्प्रदायिकैः तत् पार्श्वे स्थापितं नास्ति। योगशास्त्रस्य आदरः अस्त्येव। योगसूत्रव्याख्यातारः यद्यपि द्वैतं प्रतिष्ठापितवन्तः तथापि योगप्रक्रियायाः मालिन्यं किमपि नास्ति। योगप्रक्रिया तु सम्यगेव अस्ति। क्रियातः प्राप्तं यत् पारमार्थिकं फलं मोक्षः अस्ति तत् द्वैतं वा अद्वैतं वा यद्वा भवतु अस्माकं किम् हानिर्नास्ति अस्माकम्। अपि च तद् वक्तुं न शक्यम् इति सर्वैरप्यङ्गीकृतम् अस्ति। अशक्यमशक्यम् इति ब्रुवाणः एव एतत् एवमेव इति निश्चयमपि पण्डिताः कुर्वन्ति। अनिर्वाच्यम् इति ब्रुवाणाः पुनः एतदेवमेव अङ्गीकर्तव्यम् इत्यपि आग्रहं कुर्वन्ति इत्येव आश्चर्यं भवति। तद्यद्वा भवतु द्वैताद्वैतविवर्जितपन्थः शङ्कराचार्यैरेव उक्तमेतत्। तस्मात् योगशास्त्रस्य आदरः अस्ति। अस्य योगशास्त्रस्य प्राचीनस्वरूपं महाभारतादिग्रन्थेषु अपि लभ्यते। महाभारतग्रन्थे योगः साङ्ख्यमिति पृथक् पृथक् निरूपणं भवति।
तत्र योगस्य प्राचीनस्वरूपं दृष्टं भवति। एवम् अयं यः योगः अस्ति, अयं योगः अनेकधा भिन्नभिन्नरीत्या व्याख्यातः अस्ति। योगनाम्ना प्रचाराः अनेके सन्ति, अपि च केचित् ग्रन्थाः अपि सन्ति। एवं यावन्तः योगाः सन्ति, यथा नादयोगः इत्यस्ति, तारकराजयोगः इत्यस्ति, कुण्डलिनीयोगः इत्यस्ति, सहजयोगः इत्यस्ति, राजयोगः, योगाः भिन्नभिन्नाः सन्ति, हठयोगः। तर्हि योगः इत्यत्र वस्तुतः तत्र एवं रहस्यमस्ति। गीताग्रन्थे कृष्णेन एकं लक्षणमुच्यते, समत्वं योग उच्यते इति। तदेव वस्तुतः सर्वत्र समन्वयमानं लक्षणं। समत्वं योगः। सर्वेषां योगानां योगद्वये अन्तर्भावः शक्यः अस्ति। एकः हठयोगः, अपरः राजयोगः अथवा ज्ञानयोगः, साङ्ख्ययोगः। राजयोगः नाम साङ्ख्ययोगः एव, स एव अष्टाङ्गयोगः। हठयोगो नाम कः इति चेत्, हठ इति शब्दः घट इति शब्दादागतः। घटः नाम अयं मृन्निर्मितः नास्ति, अयं देहरूपी घटः। घटस्थयोगं पृच्छस्व। घटस्थयोगः इत्युच्यते। घटस्थयोगः नाम हठयोगः। अयं शारीरिकयोगः, शरीरस्वास्थ्यार्थं मुनिभिः प्रदत्तः योगः। सः योगः व्यायाम प्राणायामाद्यात्मना अस्माभिः दृश्यते, अनुष्ठीयते। हठयोगः देहस्य शुद्ध्यर्थं, देहस्य स्वास्थ्यार्थम् अयं योगः अस्ति। अयं शारीरिकयोगः। अयं साङ्ख्ययोगः, राजयोगः यः अस्ति, अयम् आत्मसम्बद्धः आध्यात्मिकः अयं योगः। तस्मात् एकः फिजिकल् अस्ति, अपरः स्पिरिचुवल् अस्ति। एतद् योगद्वयमेव वस्तुतः अस्ति। हठयोगः एव लोके अत्यन्तं प्रसिद्धो जातः। किमर्थमिति चेत् एतत् लौकिकयोगक्षेमं शीघ्रं ददाति। लोकयोगक्षेमकारकः यत्किञ्चित् लोके अस्तु, तस्य महती प्रसिद्धिः, प्रतिष्ठा च शीघ्रं लोके भवति। तस्मात् योगः नाम किं जातमस्ति अस्मिन् काले? व्यायामः। एवम् एवम् एवं क्रियते योगः इति जातमस्ति। किन्तु अयं शारीरिकः योगः, अयं पारमार्थिकयोगः नास्ति, अपि च स्वास्थ्यप्राप्तिः योगस्य लक्ष्यमपि नास्ति। अस्मिन् काले किं जातमस्ति? योगः नाम स्वास्थ्यार्थम् इत्यस्ति। स्वास्थ्यं योगस्य मुख्यं फलं नास्ति, तत् बै प्रोडक्ट् इत्युच्यते। तत् आनुषङ्गिकं फलं। योगाभ्याससमये स्वास्थ्यलाभोऽपि स्यात्, स्वास्थ्यहानिरपि स्यात्, वक्तुं न शक्यते। यतोहि योगः नाम अन्तःशुद्धेः उपायः। अन्तःशुद्धिकाले कदाचित् किं भवति, कर्मप्रणाशार्थं रोगादिकमपि देहे उत्पद्यते एव। योगेन पूर्णतया स्वास्थ्यमेव भवति इत्यपि न। अतः सामान्यतया इत्थमस्ति, शारीरिकस्वास्थ्यार्थं हठयोगः, किन्तु स्वरूपलाभार्थं राजयोगः, ज्ञानयोगः, क्रियायोगः। किन्तु अस्मिन् काले किम् अस्ति, योगस्य साम्प्रदायिकं ज्ञानं नश्यत् अस्ति, नष्टमेव नास्ति, नश्यदस्ति। साम्प्रदायिकं ज्ञानं किं नाम किं? परम्परातः प्राप्तं ज्ञानं। साम्प्रदायिकस्य ज्ञानस्य महत्त्वं किमस्ति इति चेत्, यत् स्वानुभवे सिद्धं ज्ञानमस्ति, तत् परानुभवसिद्धियोग्यतया यत् ज्ञानस्य सङ्क्रामणं क्रियते, तस्य सम्प्रदायः इति नाम। सम्यक् प्रदीयते इत्यत एव सम्प्रदायः।
येन माध्यमेन ज्ञानं सम्यक् प्रदीयते तस्य नाम सम्प्रदायः। भगवद्गीता भाष्ये अस्ति खलु, असम्प्रदायवित् मूर्खवदुपेक्षणीयः सर्वशास्त्रविदपि। सर्वं शास्त्रं जानन्नपि कश्चित् सम्प्रदायं यदि न जानाति तर्हि मूर्खवत् उपेक्षणीयः। मूर्खवत् सः त्याज्यो भवति, दूरे स्थापनीयो भवति। अर्थात यत् ज्ञानम् अस्ति तत् ज्ञानं स्वानुभवे सिद्धं सत् परानुभवे अपि तत् यदि सिद्ध्यति तर्हि तत् ज्ञानम् अस्माभिः उपादेयं भवति। यत्किञ्चित् ज्ञानं न भवति। आधुनिककाले किं जातमस्ति, योगविद्या इति नाम्ना असाम्प्रदायिकदृष्टयः एव आगताः सन्ति, तेन फलं न भवति। तर्हि साम्प्रदायिकं ज्ञानं कथमागच्छति इति चेत् यः अनुभवी पुरुषः अस्ति तस्मादेव साम्प्रदायिकं ज्ञानं भवति। पश्यन्तु, भवन्तः लोके भवन्तः पाककार्यं शिक्षितुम् इच्छन्ति, शिक्षयितुं नास्ति, शिक्षितुम् इच्छन्ति। तर्हि कं जनं प्रति भवन्तः गच्छन्ति? कश्चित् ग्रन्थपण्डितः अस्ति पाकशास्त्रे, यः वस्तुतः पाकं कुर्वन् स्वानुभवे पाकशास्त्रं प्राप्तवान् अस्ति, एवं क्रियते चेत् इत्थमेव फलं भवति इति अनुभवपूर्वकं यः दर्शयितुं समर्थः तं प्रत्येव भवन्तः धावन्ति। तर्हि लोके कस्य प्रतिष्ठा अस्ति? यः अनुष्ठानेन अनुभवं प्राप्तवान् तस्यैव प्रतिष्ठा अस्ति। ततः एव सम्यक् ज्ञानं प्राप्यते। तदेव सम्यक् दर्शनमिति पारमार्थिकस्तरे उच्यते। ग्रन्थपण्डितं प्रति वयं न गच्छामः। सर्वेषु शास्त्रेषु अपि इत्थमेव, केवलं ग्रन्थपाण्डित्यं न पाण्डित्यम्। तत् पाण्डित्यस्य आरम्भः भवति। तत् श्रवणम् इत्युच्यते। तत् श्रवणं मननं, श्रवणमननयोर्मध्ये बुद्धिकार्यं, ततः परं किमपि नास्ति। अतः साम्प्रदायिकं ज्ञानम् अनुभवी पुरुषादेव प्राप्तव्यं भवति। अनुभवी यदि न लभ्यते तर्हि तस्य वाक्यं शास्त्रग्रन्थः प्रमाणं भवति। तत् अतिरिच्य यत्किञ्चित् कर्तुं न शक्यते। स्वतर्कः अत्र कार्यं न करोति। साधनपञ्चके भाष्यकारेरुक्तमस्ति खलु, दुस्तर्कः परिहीयतां श्रुतिमतः तर्कोऽनुसन्धीयताम्। श्रुतिसम्मतः तर्कः आश्रियतां, दुस्तर्कः त्यज्यताम् इति। तर्काप्रतिष्ठानाधिकरणम् इत्यस्ति ब्रह्मसूत्रे। तत्रत्यांश एव तत्र श्लोके तैः वर्णितः। श्रुतिसम्मतः तर्कः आश्रयणे, स्वकल्पना नास्ति। उदाहरणमहं दर्शयामि। नारिकेलवृक्षः कर्तव्यः अस्ति अस्माभिः। कश्चित् कृषिक्षेत्रे महत् अध्ययनं सम्पाद्य आगतवान् अस्ति, सः नारिकेलवृक्षं कर्तुम् इच्छति। नारिकेलवृक्षार्थम् एवं कर्तुं शक्यम्, एवं कर्तुं शक्यं, बहु आलोचितवान् अस्ति। सः किं कृतवान् अस्ति, एकं बकेट् आनीतवान्। बकेट् मध्ये मृत्तिकां पूरयित्वा तत्र नारिकेलवृक्षारोपणं कृतवान् अस्ति। तदपि गृहस्य अन्तः एव स्थापितवान् सः। ऊर्ध्वः दृष्टवन्तः, किं क्रियते भो, नारिकेलवृक्षः क्रियते। ये नारिकेलवृक्षस्य आरोपणम् एवं न कर्तव्यं खलु, किं जानन्ति भवन्तः? एवं क्रियते चेत् कुतो न भवति इति सः इदानीं वादं करोति, तर्कं करोति। किन्तु वृद्धाः ये सन्ति ते स्वानुभूत्या जानन्ति यत् एवं नारिकेलवृक्षः न भवति। सम्प्रति तु अयं बालः अस्ति, वृक्षः किञ्चित् कालं जीवेतपि, किन्तु यदा सः वृक्षो भवति तदा अत्र टेबल् मध्ये, टेबल् उपरि, बकेट् मध्ये अस्य वृक्षस्य वृद्धिर्भवति। असाम्प्रदायिकं ज्ञानं नाम एतत्। नारिकेलवृक्षस्य निर्माणे साम्प्रदायिकं ज्ञानं तस्य नास्ति। असम्प्रदायवित् मूर्खवत् उपेक्षणीयः सर्वशास्त्रविदपि। ग्रान्थिकं ज्ञानं यद्यपि प्राप्तवान् तथापि
संप्रदायं न जानाति। तदेव ज्ञानस्य विनियोगस्य यत् तन्त्रम् उपायः स्किल् अस्ति तदेव अस्य नास्ति। अरे ज्ञानविनियोगस्य तन्त्रम् आवश्यकं खलु, तत् सम्प्रदायादेव ज्ञातव्यम्। तत् ग्रन्थे एव साक्षात् न लभ्यते। अतः वृद्धोपासनं कर्तव्यमित्युक्तम्। अनुपासितवृद्धानां विद्या नाति प्रसीदति। तस्मात् पूर्वग्रन्थाः आवश्यकाः अस्माकं कृते। एतत् योगशास्त्रस्य प्राचीनयः ग्रन्थः इदानीं प्राचीनग्रन्थः इति लभ्यते। पतञ्जलिमुनिकृतम् एतत् अष्टाङ्गयोगसूत्रमस्ति, अष्टाङ्गयोगशास्त्रं। पातञ्जलयोगः इत्यपि उच्यते। सूत्रात्मना अयं ग्रन्थः अस्ति। अस्य प्राचीनं व्याख्यानम् इदानीन्तनं प्राचीनव्याख्यानं भवति व्यासकृतं भाष्यं। व्यासभाष्यम् इत्येव प्रसिद्धिः अस्य अस्ति। व्यासभाष्यस्य पुनः व्याख्यानानि सन्ति। व्यासभाष्यस्य प्रसिद्धं व्याख्यानमस्ति तत्त्ववैशारदी इति। तस्य रचयिता अस्ति वाचस्पतिमिश्रः। स तु ज्ञायते खलु भवद्भिः, वाचस्पतिमिश्रः। सः भामतीकारः इत्येव बहु प्रसिद्धः। वाचस्पतिमिश्रकृत तत्त्ववैशारदी व्याख्यानं योगशास्त्रे बहु प्रसिद्धम्, अत्यन्तं प्रामाणिकम् इति प्रतिष्ठितमस्ति। विस्तृतं व्याख्यानं कठिनमप्यस्ति, अत्यन्तं सारवदस्ति। तत्त्ववैशारदी। वैशारदी नाम वैशारद्यं, स्फुटता इत्यर्थः। तत्त्वस्य स्फुटता, वैशारद्यं, वैशारदी। तत्र षण्प्रत्यये कृते विकल्पेन अण्प्रत्ययोऽपि आगच्छति खलु। गुण वचन ब्राह्मणादिभ्यः ष्यञ् कर्मणि च इति चकारेण अण्प्रत्ययोऽपि आगच्छति। अण्प्रत्यये आगते सति ङिप्रत्यये कृते वैशारदी, माधुरी, पाण्डिती, सौन्दरी इत्यादि शब्दाः अपि भवन्ति। माधुर्यं माधुरी, वैशारद्यं वैशारदी इत्यपि भवति। ततः परं प्रसिद्धं व्याख्यानमस्ति योगवार्तिकम् इति। योगवार्तिकस्य विरचयिता विज्ञानभिक्षुः। अयम् अत्यन्तं विलक्षणः विद्वान् आसीत्। अयं साङ्ख्ययोगस्य महान् विद्वान्। अपरं शास्त्रं कदापि सः नाङ्गीकरोति। सम्प्रदायात् प्राप्तं यद्यदस्ति द्वैतम् अद्वैतं तद्वैतम् ईदृशं द्वैतम् ईदृशम् अद्वैतम् इत्यादि भिन्नरीत्या इदानीं काले श्रूयते। तत् एकमपि सः न गृहीतवान्। सः साङ्ख्ययोगमेव प्रतिष्ठापितवान् अस्ति। विलक्षणः विद्वान् विज्ञानभिक्षुः इति। विज्ञानभिक्षोः योगवार्तिकम् अपि बहु प्रसिद्धं, व्यासभाष्योपरि विरचितं तद्व्याख्यानम्। अन्यत् बहु प्रसिद्धं व्याख्यानमस्ति भोजराजकृतं। भोजवृत्तिः इत्यप्युच्यते, राजमार्तण्डवृत्तिः इत्यपि उच्यते। भोजराजकृतं व्याख्यानं राजमार्तण्डवृत्तिः, तदपि बहु सुन्दरं व्याख्यानमस्ति। एतत् साक्षात् योगसूत्रस्य एव व्याख्यानमस्ति, व्यासभाष्यस्य नास्ति, योगसूत्रस्य साक्षात् व्याख्यानम्। अन्यान्यपि व्याख्यानानि सन्ति योगसूत्रस्य। रामानन्दयतिः इति कश्चित् महान् जनः आसीत्। तस्य मणिप्रभा इति व्याख्यानं प्रसिद्धमस्ति। अन्यः अस्ति नारायणतीर्थः इति। तस्य ग्रन्थद्वयं लभ्यते। सूत्रार्थबोधिनी इति एकः व्याख्याग्रन्थः, अपरः व्याख्याग्रन्थः अस्ति योगदर्शनम् इति। विज्ञानभिक्षोः सम्प्रदाये एव आगतः। तस्य छात्रः इति प्रसिद्धः अस्ति भावगणेशः इति। भावगणेशस्य अपि व्याख्यानमस्ति। भावगणेशस्य व्याख्यानस्य किमपि नामधेयमस्ति, न स्मर्यते इदानीं। भावगणेशस्य व्याख्यानमप्यस्ति, किमपि व्याख्यानमस्ति। तत् योगसूत्रस्य साक्षात् व्याख्यानमस्ति। नागेशभट्टः
अयं व्याकरणशास्त्रे बहु प्रसिद्धः। नागेशभट्टः योगसूत्रे व्याख्यानं विरचितवान्। तस्य व्याख्यानस्य नाम छाया इति। छायाव्याख्यानं विरचितवान्। अर्वाचीनकाले अपि बहु प्रसिद्धम् एकं व्याख्यानमस्ति, भास्वती इति अस्य नामधेयं। भास्वती व्याख्या। संस्कृते विरचितम् इदं व्याख्यानम् अन्यान्यभाषासु अपि अनूदितमस्ति। भास्वती व्याख्यानं। भास्वती व्याख्यानस्य कर्ता भवति हरिहरानन्द आरण्य स्वामी। अयमपि वङ्गीयः एव आसीत्। हरिहरानन्दारण्यस्वामिनः वङ्गीयाः एव, किन्तु एतद् बहु सुन्दरं व्याख्यानम्। अर्वाचीनव्याख्यानेषु अतीव सुन्दरम्, अत्यन्तं सार्थकमस्ति, किञ्चित् विस्तृतमप्यस्ति। अस्य आङ्ग्लानुवादः, वङ्गानुवादः, हिन्द्यनुवादः सर्वमेव लभ्यते। एवम् आधुनिककाले अन्यान्यपि हिन्दी इत्यादि देशभाषासु व्याख्यानानि लभ्यन्ते। एवं व्याख्याग्रन्थाः अत्र ये सन्ति ते योगशास्त्रस्य सम्प्रदायं वर्धितवन्तः। ततः परं पतञ्जलिमुनिः यः अस्ति, पतञ्जलिमुनिः यः सूत्रकारः, तस्य देशकालयोः किञ्चित् चर्चा कृता अस्ति पण्डितैः। पतञ्जलिमुनेः कालः क्रिस्ताब्दपूर्व द्वितीयशतकम् इति उच्यते। द्वितीयशतकं, तत्रापि भाण्डार्कर् महोदयेन 158 क्रिस्ताब्दपूर्व 158 पतञ्जलिमुनेः समयः इति निर्धारितवान् अस्ति। एषः एव निर्णयः अनेकैः आदृतः अस्ति। अयं पतञ्जलिमुनिः आदिशेषस्य अवतारः इत्यपि प्रसिद्धः अस्ति। तद् भवद्भिः ज्ञायते एव। अयं पतञ्जलिः महाभाष्यमपि विरचितवान्, आयुर्वेदशास्त्रग्रन्थमपि विरचितवान् इत्यस्ति। योगाभ्यासकाः योगाभ्यासात् पूर्वं कञ्चित् श्लोकं पठन्ति। प्रायः अत्रापि स्यादिति मन्ये। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। यः योगेन चित्तस्य मलम् अपाकरोत्, पदेन वाचां मलम् अपाकरोत्, अपि च वैद्यकेन योगेन चित्तस्य पदेन वाचां मलं शरीरस्य मलम् अपाकरोत्, निवारितवान्, तं मुनिश्रेष्ठं प्राञ्जलिः भूत्वा अहं प्रणतोऽस्मि इति अस्मिन् श्लोके उक्तमस्ति। अत्र किम् अस्ति? जीवनस्य अभ्युदयार्थं, जीवनादनन्तरम् आत्मलाभार्थं कर्णत्रयशुद्धिरावश्यकी इति सामान्यः अयं नियमः, सामान्योपदेशः शास्त्रे। कर्णत्रयशुद्ध्यर्थमेव शास्त्रोपदेशः कृतः अस्ति। शरीरं, मनः, वाक् इति कर्णत्रयमस्माकं। श्रीकृष्णादिवरपि तथा उक्तमस्ति खलु, शारीरिकं तपः, वाचिकं तपः, शारीरिकं तपः, एवमुक्तमस्ति खलु। पतञ्जलिमुनिः केवलम् एकः सम्प्रदायः इदानीं कर्णत्रयशुद्धिकारकाणि शास्त्राणि प्रदत्तवान्। वाक्शुद्ध्यर्थं महाभाष्यं, पुनः शरीरशुद्ध्यर्थम् आयुर्वेदीय वैद्यकशास्त्रमस्ति।
वैदिकशास्त्रग्रन्थः कः इति तु किञ्चित् चर्चास्पदमस्ति अस्मिन्नपि काले, किन्तु सम्प्रदाये इत्थं ग्रहणमस्ति, चरकसंहिता इति कश्चित् ग्रन्थः अस्ति। चरकसंहिता इति, चरकसंहिता, चरकः इति केनचित् मुनिना विरचितः ग्रन्थः इति उच्यते सामान्यतया, किन्तु चरकसंहितायां पतञ्जलिः, चरके पतञ्जलिः इति उद्धरणानि लभ्यन्ते अन्यानि ग्रन्थेषु। तस्मात् चरकसंहितायाः कर्ता पतञ्जलिः इत्यपि कैश्चित् अनुमानं क्रियते, कैश्चिदित्थं क्रियते चरकसंहितायाः व्याख्याग्रन्थः तेन विरचितः इति, चरके पतञ्जलिः इति आगच्छति। सः ग्रन्थः इदानीं न लभ्यते। यदि चरकसंहिता एव अस्य साक्षात् ग्रन्थः अस्ति तर्हि सः ग्रन्थः अद्यापि उपलभ्यते एव। एवं चित्तरूपकरणशुद्ध्यर्थं योगशास्त्रम्, एवं शरीरशुद्धिः, वाक्शुद्धिः, चित्तशुद्धिः इति शुद्धित्रयं सम्पादनीयम् इति यत् शास्त्रोपदेशं कृतवन्तः पूर्विकाः, तदर्थम् एतत् शास्त्रत्रितयमपि प्रदत्तवान् एकः एव मुनिः, अयं भगवान् पतञ्जलिः। ततः परं यः भाष्यकारः श्रूयते व्यासः इति, सः महाभारतकर्ता व्यासः नास्ति, ब्रह्मसूत्रकर्ता व्यासोऽपि नास्ति, अयं भिन्नः कश्चित् व्यासः। किन्तु अन्यथा ग्रहणं सम्प्रदाये मध्ये मध्ये दृष्टं। यथा वाचस्पतिमिश्रः भ्रमेण किं कृतवान् अस्ति, महाभारतादिकर्ता यः भगवान् व्यासः अस्ति स एव व्यासभाष्यकर्ता इत्यपि सः उक्तवान् अस्ति। विज्ञानभिक्षुप्रभृतीनामपि एषा भ्रान्तिः अस्ति। महाभारतकर्ता व्यासः अयं नास्ति। प्रथमतः अस्ति महाभारतकर्तुः ग्रन्थशैली भिन्ना अस्ति, तत्र वैदिकशैली दृश्यते, वैदिकप्रयोगाः दृश्यन्ते, तद् वाक्यं भिन्नमेव दृश्यते, व्यासभाष्यस्य वाक्यं भिन्नतया दृश्यते। द्वितीयं व्यासभाष्ये द्वैतं प्रतिष्ठापितं, महाभारतादिग्रन्थकर्ता व्यासः द्वैतम् इच्छति इति वयं न जानीमः। अन्यः अपि विषयः अस्ति, महाभारतकर्तुः व्यासस्य कालः अस्ति 5,000 वर्षतः पूर्वतनकालः, किन्तु पतञ्जलिमुनेः कालः यः अस्ति ख्रीष्टाब्दपूर्व द्वितीयशतकम् इति यदुच्यते, तत्काले कृतानां सूत्राणां व्याख्यानं महाभारतकर्ता कृतवान् 3,000 वर्षेभ्यः प्राक्तनः। ततः अपि 3,000 वर्षेभ्यः प्राक्तनः महाभारतकर्ता व्यासः यः अस्ति सः अस्य सूत्रस्य व्याख्यानं कृतवान् इति तु हास्यास्पदं स्यात्। अन्यत् योगशास्त्रे बौद्धसम्प्रदाये बुद्धात् परवर्तिनि काले दीर्घकालादनन्तरं 4 सम्प्रदायाः आगताः। वैभाषिकसम्प्रदायः, योगाचारसम्प्रदायः, चत्वारः सम्प्रदायाः भवतु। तत्र योगाचारसम्प्रदायः इति अस्ति, तस्य अन्यत् नामधेयमस्ति क्षणिकविज्ञानवादः इति। क्षणिकविज्ञानवादः, तस्य खण्डनम् अयं व्यासभाष्यकारः करोति। क्षणिकविज्ञानवादस्य खण्डनं व्यासभाष्ये दृश्यते। तेनापि ज्ञायते महाभारतकर्ता व्यासः अयं न भवति। अपि च ब्रह्मसूत्रकर्ता व्यासः अपि अयं न भवति, यतोहि ब्रह्मसूत्रे योगप्रत्युक्ताधिकरणम् इत्येव अस्ति। स्वग्रन्थस्यैव खण्डनं विरचयति वा? तस्मात् अयं व्यासः इति कश्चित् भिन्नः व्यासः। अपि च मया अवलोकितमस्ति, अयं व्यासः इति शब्दस्य प्रयोगं सम्यक् न जानाति। इति यः शब्दः अस्ति, कदाचित् वाक्यार्थपरामर्शकः, कदाचित् पदार्थपरामर्शकः इत्ययं प्रसिद्धः अस्ति। इति शब्दः
इति शब्दं प्रयोक्तुं न जानाति। यत्र कुत्रापि इति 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 प्रयुङ्क्ते। केचित् जनाः लोके सन्ति, अहं गच्छामि इति, पश्यामि इति, श्वः अस्तु इति, कथञ्चित् इति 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 प्रयुञ्जते। अयं व्यासः अपि इति शब्दप्रयोगं न जानाति। भगवान् व्यासः यः अस्ति स तु महान् जनः इति शब्दप्रयोगं न जानाति इति ब्रुवाणः वयं मूर्खाः। तस्मात् सः व्यासः अन्यः, अयं व्यासः अन्यः। अस्य व्यासस्य समयः द्वितीयशतकम् इति कथयन्ति। द्वितीयशतकं क्रिस्ताब्द द्वितीयशतकं व्यासस्य समयः इति निश्चयः कृतः अस्ति। एवम् अन्यान्य व्याख्याग्रन्थाः अपि सन्ति। शङ्कराचार्यनाम्ना किञ्चित् व्याख्यानं लभ्यते। शङ्कराचार्यनाम्ना योगशास्त्रस्य। एवं योगशास्त्रस्य अहं स्थूलं परिचयं प्रदत्तवान्, अत्यन्तं स्थूलं परिचयं प्रदत्तवान्। यतोहि अस्माकं वर्गाः अपि अत्यन्तं मिताः एव सन्ति। मिते काले वर्गः समापनीयः अस्ति विषयः। तदर्थम् एकस्मिन् वर्गे प्रायः सूत्रद्वयं पठनीयं भवति। 51 सूत्राणि सन्ति अस्माकम् इदानीं पादे। पातञ्जलयोगशास्त्रग्रन्थः यः अस्ति तस्मिन् ग्रन्थे 4 भागाः सन्ति। पादः इति व्यवह्रियते। प्रथमपादः समाधिपादः, द्वितीयपादः साधनपादः, तृतीयपादः विभूतिपादः, चतुर्थपादः भवति कैवल्यपादः इति। समाधिपादः इदानीं पाठ्यत्वेन अस्माकम् अस्ति, यत्र 51 सूत्राणि सन्ति। तदर्थम् एकस्मिन् वर्गे प्रायः सूत्रद्वयं द्रष्टव्यं भवति। सभाष्यम्। इतः परं योगशास्त्राध्ययने आवश्यकं यत्किञ्चित् अस्ति चेत् वयं काले काले एव तत् पश्यामः। तत्तत् काले एव। अहं केवलं स्थूलदृष्ट्या इदानीम् उक्तवान्। तर्हि भवतु अद्य। आध्यात्मिकः साध्यात्मिकः न भवति। आसनम् इत्यनेन एवं यत् डान्स् क्रियते खलु तत् न उक्तं। स्थिरसुखम् आसनम् इति सूत्रम्। आसनं प्रतिपादयितुं पातञ्जलयोगशास्त्रे एकमेव सूत्रमस्ति, स्थिरसुखम् आसनम्। अर्थात् चित्तोद्वेगः, चित्तस्य भङ्गः यथा न स्यात् तथा सुखेन तद् विना डिस्टर्बेंस स्थातुं जो भंगी हो सकती है उसको बोलते हैं आसन। वो जो भी हो, आराम से बैठना चाहिए ध्यान करने के लिए। जब आप ऐसा करके, ये करके, सर्कस करके बैठते हैं तो 10 मिनट तक भी ध्यान नहीं कर पाते हैं। मतलब ये डांस वाला योग जो है ये इस योग में नहीं है। पतंजलि नामना तत् स्थापितमस्ति। पतंजलि तत्र स्वर्गे वा ब्रह्मलोके वा स्थित्वा प्रायः तर्जयन् अस्ति, अरे मया अयं योगः न उक्तः, भवन्तः मन्नाम्ना कथयन्ति। स योगः नास्ति तत्र। आसनं नाम सः अर्थः। तस्मात् वक्तव्यम् अत्र बहु अस्ति। मया किमपि न उक्तम्। अद्य किञ्चित् अत्र किञ्चित् अत्र किञ्चित् अत्र किञ्चित् एवम् उक्तं मया। तर्हि अज्ञानस्य बन्धकत्वम् उक्तं, बन्धनस्य कारणम् अज्ञानं। तर्हि अज्ञान उच्छेदार्थं यद् वक्तव्यं, यत् कर्तव्यं तदेव अस्मिन् शास्त्रे उक्तमस्ति। शरीरमेव बन्धकम् इति न उक्तं शास्त्रे। अज्ञानं बन्धनं, शरीरं बन्धनम् इति न। अज्ञानस्य फलं शरीरं, किन्तु शरीरमेव न बन्धनम्। अस्तु।